ओम श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण स्तोत्र। सत्यव्रत क्षेत्र ललाम भूतो बाहासरित्तीर विराजमानः। मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधिपूर्णचन्द्रे आचारशीलैरवितो वरिष्ठः। आशास्यमानः परभक्तियुक्ते नारायणो भाति सहैव लक्ष्म्यां। श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः। सतसंप्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति। आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रैकजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः। भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकैः। अत्यन्वयान्वयद्विद्वदग्र्यैः सुस्वद्वरेरद्वरवेदिदीप्रेः। श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः। श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वम्। यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि। देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः। त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि। अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः। विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः। अस्तोकभोग्या
ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकैः अत्यन्वयान्वयद्विद्वदग्र्यैः सुस्वद्वरेरद्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ
कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यविदानभाजः श्रीवेङ्कटाचार्यमुखा कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दब्रेतरे धामनिवर्धमानो दब्रं परमधाम समाश्रितोऽसि अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरवितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः
कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूके अत्यन्वयान्वयद्विद्वदग्रे सुस्वद्वरेरद्वरवेदिदीप्रे श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बीत्यविदानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरेधामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रे
आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनी प्रकृष्टः द्विजाद्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकैः अत्यन्वयायान्वयद्विद्वदग्र्यैः सुस्वद्वरेरद्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या
पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्यां। श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति। आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रैकजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकैः अत्यन्वयान्वयद्विद्वदग्रे सुस्वद्वरेरद्वरवेदिदीप्रेः। श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः। श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वम्। यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वम्। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः
त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बीत्यविदानभाजः श्रीवेङ्कटाचार्यमुखा कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावा सरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरवितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशमुवीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूकैः
अत्यन्वयान्वयद्विद्वदग्रे सुस्वद्वरेरद्वरवेदिप्रे श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वान् अपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम् आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरभितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्यां श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं
त्वदीय सेवा फलमामनन्ति आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थ सिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायण नाम रूपः त्वमत्र भासीति विभावये त्वाम् आत्रेय गोत्रे कजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूके अत्यन्वयान्वयद्विद्वदग्रे सुस्वद्वरेरद्वरवेदिदीप्रेः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखा कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो
अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखी प्रकृष्टो यर्षाणि पालै नारायणो यत विभाति लक्ष्म्याम्। आत्रेयगोत्राम्बुधिपूर्णचन्द्रेः आचारशीलैरवितो वरिष्ठः आशास्यमानः परभक्तियुक्तेः नारायणो भाति सहैव लक्ष्म्याम्। श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सतसम्प्रदाया वनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति। आस्ते कदिव्याद्वरयेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रैकजनि प्रकृष्टः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूके अत्यन्वयान्वयद्विद्वदग्रे सुस्वद्वरेरद्वरवेदिदीप्रे। श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसः किल विप्रवर्यः श्री श्रीनिवासा ध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं। यमपयं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्रापन वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्या मृतवाहिनीशात् यूपः समुच्छायमुपेतो भूयः त्वदीयधामो ज्वलतामुपेयात्। आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनिवर्धमानो दभ्रं परमधाम समाश्रितोऽसि।
अदब्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समोद्भवन् श्यामलः व्यवाहः अस्तोकभोग्या ध्वरः व्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामसमृद्धिं सकलामुपैतो देवसमाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातो अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि।